Namaste devotees. Today it is Phalgun Amavasya with Variyaan Yoga. So in this video let's listen to a very powerful Mother Goddess Lakshmi Mantra. This mantra is taken from Lakshmi Narayan Samhita and this mantra is told by Mother Lopamudra. By listening to this powerful mantra today with devotion for 108 times each in the morning and evening, financial security will be obtained, comfortable and luxurious life will be obtained, confidence along with leadership quality will be obtained, and also prosperous life will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all options. Also comment as Om Shri Padmaye Namaha. मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये। मातर्नमामि कमले पद्मा आयते सुलोचने। अब्धिजे विष्णुपत्नि त्वं प्रसीद सततं प्रिये।